वंशप्रियाय नमः ओम वंशवर्तिकाय नमः ओम देवदेवत्याय नमः ओम अक्षय बाल द्रभाग्नि नमः ओम इति श्री सुब्रह्मण्य स्वामी अष्टोत्तर सदनामावली संपूर्णं योबां पुष्पं वेद पुष्पपान् प्रजापा पुष्पान् भवति चन्द्रमापा अपां पुष्पं पुष्पपान् प्रजा पुष्पान् भवति एवं वेद योबायतनं वेद मायतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद मायतनवान् भवति आगोवा अग्नेरायतनम् आयतनवान् भवति एवं वेद योभा आयतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद मायतनवान् भवति आभोवे वायोरायतनं मायतनवान् भवति एवं वेद यो वा आयतनं वेद मायतनवान् भवति अशो वेद वन्मपामायतनम् आयतनवान् भवति यो पुष्यतवेद आयतनं वेद मायतनवान् भवति आभोवे पुष्यतवेद आयतनम् आयतनवान् भवति एवं वेद यो वा आयतनं वेद मायतनवान् भवति चन्द्रमापा अपामायतनम् आयतनवान् भवति